प्रिय भक्तों नमस्कार। नवरात्रि के 8वें दिन देवी महागौरी की पूजा की जाती है। पौराणिक कथाओं के अनुसार देवी पार्वती ने भगवान शिव को अपने पति के रूप में पाने के लिए घोर तपस्या की, जिसके कारण वह काली और कमजोर हो गई। उनकी दृढ़ता और शुद्ध भक्ति को देखकर भगवान शिव ने उनसे विवाह किया और देवी पार्वती को गंगा के पवित्र जल से स्नान करवाया। इस पर उनका रंग सुनहरा और दीप्तिमान हो गया। तभी से उन्हें महागौरी के नाम से जाना जाता है। नवरात्रि में जो भक्त देवी महागौरी की पूजा करते हैं, उनकी समस्त मनोकामनाएं पूरी होती हैं। तो आइए हम भी आपको देवी महागौरी के मंत्र, बीज मंत्र, प्रार्थना, स्तुति, ध्यान, स्तोत्र और कवच का पाठ बता रहे हैं। आप भी श्रद्धा और भाव से श्रवण करें। ओम देवी महागौर्यै नमः। श्री क्लीं ह्रीं वरदायै नमः। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं। वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरुधरां महागौरी भजे। पटांबर परिधानां मृदुहास्या नानालंकार भूषितां मंजेर हार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्ल वंदना पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चंदनगंधलिप्तां सर्वसंकटहंत्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुख शांतिदात्री धनधान्यप्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरुधरां महागौरी भजे। पटांबर परिधानां मृदुहास्या नानालंकार भूषितां मंजेर हार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्ल वंदना पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चंदनगंधलिप्तां सर्वसंकटहंत्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुख शांतिदात्री धनधान्यप्रदायिनीं डमरुवाद्य प्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरुधरां महागौरी भजे। पटांबर परिधानां मृदुहास्या नानालंकार भूषितां मंजेर हार केयूर किंकिणी रत्न कुंडल मंडितां प्रफुल्ल वंदना पल्लवाधरां कांतकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चंदनगंधलिप्तां सर्वसंकटहंत्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुख शांतिदात्री धनधान्यप्रदायिनीं। डमरुवाद्य प्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छित कामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालंकार भूषितां मंजेरहार केयूर किंकिणी रत्नकुंडल मंडितां प्रफुल्लवंदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालंकार भूषितां मंजेरहार केयूर किंकिणी रत्नकुंडल मंडितां प्रफुल्लवंदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो, कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालंकार भूषितां मंजेरहार केयूर किंकिणी रत्नकुंडल मंडितां प्रफुल्लवंदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं। ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुख शांतिदात्री धनधान्य प्रदायिनी डमरुवाद्य प्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनीं। पूर्णन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट्। पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृत शेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालंकार भूषितां मंजेरहार केयूर किंकिणी रत्नकुंडल मंडितां प्रफुल्लवंदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चंदनगंधलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृत शेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालंकार भूषितां मंजेरहार केयूर किंकिणी रत्नकुंडल मंडितां प्रफुल्लवंदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चंदनगंधलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृत शेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालंकार भूषितां मंजेरहार केयूर किंकिणी रत्नकुंडल मंडितां प्रफुल्लवंदना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं। कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु नभो गृहो च पादयो, ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसंकटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां, ह्रीं बीजं मां हृदयो, क्लीं बीजं सदा पातु। नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृत शेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वंदे वाञ्छित कामार्थे चंद्रार्धकृत शेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्विनी। पूर्णन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूल डमरोधरां महागौरी भजे। पटाम्बर परिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहार केयूर किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयीं महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो।